ज्योतिर्मयं वाङ्मयम्। पठ्यताम्। नवमोऽध्यायः। सप्तमः तु जातः, सप्तमोऽपि जातः, अष्टमोऽपि जातः। नवमः अन्तिमः अवशिष्यते। अन्तिमः अस्मिन् त्रिपुरारहस्यस्य ज्ञानखण्डे हाँ जी। 23 संख्यका अध्यायाः सन्ति। तेषु 8 संख्यका अध्यायः सम्पूरितः। इदानीं नवमोऽध्यायः। नवमोऽध्यायः। श्रुत्वेत्थं प्रियया प्रोक्तं हेमचूडोति विस्मितः हर्षगदगदया वाचा पुनर्वक्तुं प्रचक्रमे। गताध्याये किमासीत्? संसार आख्यायिका विवरणे अष्टमोऽध्यायः। संसाराख्यायिका किमासीत्? परा चित्तिर्मे जननी सखी बुद्धिर्मता मम। अस्यापि पुरा हेमलता ज्ञापयति स्म यत् मम माता मां क्रीडनाय एका सखीं दत्तवती। सा च सखी कयाचित् वारधुष्याः संसर्गेण दूषिता। सा कमपि पुरुषेण संयुक्तः 5 पुत्रान् प्रसूतवती। तस्य मम माता चितिः आसीत् और मम सखी बुद्धिः आसीत्। तस्य मनः इत्यस्य मनसः संसर्गेण सा दूषिता। तदनन्तरं मोह इत्यादि परम्परया यत् संसारचक्रम् आसीत् तस्य निरूपणम् आसीत् संसाराख्यायिका विवरणे अष्टमे अध्याये। अत्र किञ्चित् अस्य तात्पर्यदीपिनी अपि पठ्यते भवता। तत्र किमपि विशिष्टं तात्पर्यदीपिकायां तात्पर्यदीपिका अपि पठ्यते। तात्पर्यदीपिका मम पार्श्वे नास्ति। अच्छा, भवता केवलं श्लोकमात्रं पठ्यते। श्लोकमात्रम् एव अत्र वर्तते। अत्र नोनाकपद्यैः नोनाङ्क स्वात्मतत्त्वं विविच्य वै हेमचूडः स्वात्मसंस्थां प्राप्त इत्येतदुच्यते। पुनः हेमलेखां वक्तुं पठ्यताम्। धन्या प्रियेसि निपुणा अहो ते ज्ञानवैभवम्। किं वर्णयामि यत् प्रोक्तमाख्यारूपतया अखिलम्। अखिलं ज्ञानस्य वैभवं माहात्म्यं यत् स्वात्मवृत्तम् अखिलम् अन्यापदेशेन आख्यानतया प्रोक्तम्। वो आत्मनः आत्मलाभात् परो लाभः नास्ति इति कवयो विदुः इति वचनात् आत्मलाभात् परं किमपि नावशिष्यते, प्राप्तव्यं नावशिष्यते। अतएव ज्ञानस्य माहात्म्यं यस्मात् भवत्या स्वात्मवृत्तम् अखिलम् अन्यापदेशेन आख्यानतया प्रोक्तम्। अतः किं वर्णयाम, अतः परं किं वर्णयाम? एकः
द्वितीयः पृष्ठे सति अतः परं किं श्रोतुमिच्छति इति वा अस्य अर्थः। जी। किं वर्णयामि यत् प्रोक्तम् आख्यारूपतयाखिलम्। एवं एवं विधं स्ववृत्तं मे नाभवत् विदितं क्वचित् त्वदुक्त्या अहं सम्प्रति तत् करामलकवत् स्फुटम्। क्वचित् काले तत् स्वात्मवृत्तं कामक्रोधलोभादिना दुःखानुभवरूपं जी। नाभवद्विदितं। स्वात्मवृत्तं में पुरा विदितं नाभूत्। यत् पुरापि एकवारं हेमलेखास्मै वैराग्यम् उपदिष्टवती, जी। किन्तु तेन स भूय एव विषण्णः। वैराग्यं भवति शुद्ध सत्वस्य कार्यं, शुद्ध सत्वगुणेन वैराग्यं जन्यते। तो तदानीं केवलं मर्कटवैराग्यम् उत्पन्नं, तेन असौ राजा भूय एव अवसन्नः। तत्र क्रोधलोभादिना दुःखानुभवरूपं किमासीत् स्वात्मवृत्तं उपदेशेन आख्यानतया प्रोक्तं न त्वदुक्त्या सम्प्रति तत्करामलकवत् शतं। पुरा नाम अस्य द्वितीयवारं यदानीं हेमलता अस्मै राज्ञै आत्मतत्त्वं विज्ञापितवती। संसार तत्र स्व मातुः सखीः और तस्य संतति इति रूपेण तस्य आख्यायिकया यदानीं स्वात्मा आत्मज्ञानम् उपदिष्टवती, तदानीं सतु संपूर्णं करामलकवत् संपूर्णं स्पष्टतया ज्ञातवान्। स्मरामि अनुभवान्। स्मरामि अनुभवामि अन्तरहो लोकक्रियाद्भुतः का सा पराचितिर्माता कथं तस्यास्तु नो जनिः केवा वयं स्वरूपं किमस्माकं तद्ब्रवीहि मे इति पृष्टा हेमलेखा रामोवाच प्रियं पति प्रति नाथ शृणु प्रवक्ष्यामि तस्य गूढा। किञ्चित् तात्पर्यदीपिनी अवलोक्यते। स्फुटम् अतीतं स्मरामि वर्तमानम् अनुभवामि अन्तः स्वात्मनि लोकानां क्रिया व्यवहारः। स्मरामि अनुभवामि अन्तरहो लोकक्रियाद्भुता का सा पराचितिर्माता कथं तस्यास्तु नो जनिः। या पुरा संवित् इति पञ्चदशीकारेण प्रोक्तं। संविदेशा तथा मास्वर्त्वहायनेषु संविदेशा स्वयं प्रभा नोदेति नास्तमायाति संविदेशा स्वयं प्रभा। तो सा संवित स्फुटम अतीतम स्मरामि वर्तमानम स्वामी अनुभामि। चरण इदानीं ध्वनि न आयाति। अच्छा, ये अहं पुनः संयोजयिष्यामि। शोभन। स्फुटम अतीतम स्मरामि वर्तमानम अनुभवामि स्वात्मनि लोकानां क्रिया व्यवहारः। तो लोक व्यवहारे आत्मनः सातत्यं केवा वयं स्वरूपं किम अस्माकं तद्ब्रीहि इति पृष्टा हेमलेखा रामो उवाच प्रियं प्रति। इदानीम् आगच्छति। प्रणमामि श्रीचरणः। नारायण नारायण। दिवाकर महाभाग। केवा वयं स्वरूपं किमस्माकं तद्ब्रवीहि मे इति पृष्टा हेमलेखा रामोवाच प्रियं प्रति। महासती मे जननी इत्यादि आख्यानेन परिचितेरुपेयता उक्ता स्वस्य तदंशात्मत्वं च उक्तम्। ये पुरा आख्यानं बहुधा स्मृतं। तत्र का सा परा उपेयस्वरूपं पृष्ट्वा स्वात्मरूपं पृच्छति। सा परा उपेयस्वरूपं का केवा वयं स्वरूपं किमस्माकं तद्ब्रवीहि मे इति पृष्टा हेमलेखा राम उवाच। अत्र रामोवाच मन्ये विसङ्गतं प्रतीयते। हे राम, हारितः भगवान् दत्तात्रेयः रामम् एवं संबोधयेत्। रामोवाच प्रियं पति।
देहादेरनात्मत्वनिश्चयात् पुरुषादिसंज्ञायाः संघातनिष्ठत्वेन के इत्यात्मनः संज्ञाविषयोऽयं प्रश्नो ज्ञेयः। ज्ञेयः। अग्रे पठ्यतां, मूलं पठ्यतां, मया तात्पर्यदीपिका पठ्यते, तात्पर्यदीपिका श्राव्यते। दिवाकर जी, ये ऑन क्रियते दिवाकर महाभाग स्वकीय माइक अत्र ध्वनि न आयात्। दिवाकर जी जस्ट तस्सिणो प्रवक्ष्यामि गूढार्थमिदमादरात् विचार्यात्मनो रूपं बुद्ध्या अत्यन्तविशुद्धया न दृश्यम्। इदानीं हे नाथ, इदानीं गूढार्थं प्रविश्यामि। एतावता स्थूलम् आख्यायिका इत्यादि मिश्रेण मया आत्मतत्त्वं निरूपितम्। इदानीम् अहं गूढार्थं प्रवक्ष्यामि, आदरात् शृणु। विचारय आत्मनो रूपं बुद्ध्या अत्यंत विशुद्धया। तो विचारय आत्मना रूपं तत् मत्तः अस्य पारमार्थिकं रहस्यं अधिगम्य कया अत्यंत विशुद्धया बुद्ध्या, जी ये मलिनया बुद्ध्या, मात्र बुद्धेः विशुद्धिः नाम ये मतान्तरे भेदाः इत्यादि मतान्तरेषु या प्रसक्तिर्भवति तद्भवति बुद्धेः मालिन्यं, कालुष्यं। तो तत्सर्वम् अपहाय, तत्सर्वं विहाय विशुद्धया बुद्ध्या, अत्यंत विशुद्धया बुद्ध्या आत्मविचारं क्रियताम्। अयं प्रश्नः तत्त्वार्थदीपिका पठ्यते। अयं प्रश्नार्थो गूढो वक्तुम् अशक्य एव, तथापि किञ्चित् उत्तरं वक्ष्यामि। यत् पुराणेन प्रोक्तं, के वा वयं, किम् अस्माकं किं स्वरूपं, तो यत् राज्ञा यत् पृष्टं तत् अतीव निगूढं, तत् गूढं और तदेवाह विचारय। अत्र वस्तुसिद्धिः ज्ञानमार्गे विचारेणैव भवति, वस्तुसिद्धिस्तु विचारेणैव भवति इति पंचदशी विवेकचूडामणौ पंच वस्तुसिद्धिः विचारेणैव। विचारयात्मनो रूपं बुद्ध्या अत्यन्तविशुद्धया आत्मनः शुद्धस्वरूपे विदिते पराचितिर्विदितप्राय एवेति प्रथमप्रश्नम् उपेक्ष्य द्वितीये उत्तरं क्रियत इति भावः। स्वयमेव विचारय, विचारस्तु स्वयमेव कर्तव्यम्, स्वयमेव विचारः स्यात्। तो तत्र उपायम् आह। विचारे किं भवति, अत्यन्तविशुद्धया बुद्ध्या विचारः क्रियते। तो विशुद्धया बुद्ध्या एकस्तु भवति बुद्धेरन्तःकरणस्येन्द्रियादिद्वारा बहिर्मुखत्वम् अशुद्धिः। बुद्धिः यदानीं मनादि उपहितं चक्षुरादिद्वारा बहिर्निर्गम्य व्याप्यान् घटादीन् व्याप्त्वा तत्र बहिर्मुखतया विषयेन्द्रिय सन्निकर्षजन्य प्रमां जनयति, तदानीं सा अशुद्धम्। और शुद्धा भवति यदानीं विषयेन्द्रिय अवहितकरणेन्द्रिय संचारवतां मनस एकाग्रमनस्कानां यदानीं सा बुद्धिः अंतर्मुखतया स्वात्मानं जानाति। कथं जानाति? स्वप्रकाशकत्वेन। यदानीं बुद्धिः स्वप्रकाशं स्वप्रकार्ये बुद्धि येन प्रकाश्यते तं जानाति। यद्वा प्रत्यभिजानाति बुद्ध्यातीतम् अंतःकरण असंभिन्नत्वेन असंभिन्न रूपेण स्वात्मानं यदानीं जानाति, तदानीं सा बुद्धिः शुद्धा, यद्वा अत्यंत विशुद्धा। बुद्धेरन्तःकरणस्येन्द्रियादिद्वारा बहिर्मुखत्वम् अशुद्धिः, तत्परित्यागेन अंतर्मुखत्वं हि शुद्धिः। तथा च बाह्यदेहादौ अनात्मत्वं निश्चित्य बुद्धेरन्तर्मुखता संपादनेन आत्मस्वरूपं स्वयमेव ज्ञातुं शक्यम् इति भावः। तो आत्मा यतो हि आत्मा अतएव स्वयमेव ज्ञातव्यं। स्वप्रकाशत्वात् स्वसंवेद्यत्वात् तत्र मया ज्ञातेन अन्यस्य ज्ञानं न भविष्यति। गुरुणा विज्ञानेन शिष्यस्य ज्ञानं न भवति। शिष्येन स्वयं
स्वात्माभेदेन अभ्युपगन्तव्यम्। न दृश्यं नापि तद्वाच्यं मतो वक्ष्यामि तत्कथम्। स्वरूपो वै कुतो व्यास्यति मातरम्। अच्छा, भवतां माइक्स ये ध्वनि सम्यक् न आयाति। न दृश्यं नापि तद्वाच्यं मतो वक्ष्यामि तत्कथं। तस्य निरूप्यत्वं, तस्य निरूपणं यद् दृश्यं स्यात् वाच्यं स्यात् तस्मिन् कश्चित् गुणः क्रिया जातिः विशेषणं सम्बन्धः समवाय इत्यादीन् अधिकृत्य एव किमपि वक्तुं शक्यते। यतो हि येषाम् अभावे वक्ष्यामि तत्कथं। ज्ञाते स्वात्मस्वरूपे वै ततो ज्ञास्यसि मातरम्। तो ये मम माताया पुरा प्रोक्तं सा पराचित, मम माता पराचितिः, तो सा स्वात्मा भिन्ना, स्वात्मा भेदेन श्रूयतां कठोपनिषदेपि वर्तते। या ये माता महात्रिपुर सुंदरी स्वात्मा भेदेनैव अभ्युपगम्यते। ये किं वर्तते? अरुणा करुणातरङ्गिताक्षीं धृतपाशाङ्कुश पुष्पबाणहस्ता पुष्पबाणचापाम् अणिमादिविरावृता मयूखे अहमित्येव भावयते भवानी। अहम् इत्येव विभावयामि इति आत्मनेपदं। अहमर्थरूपेण अहं भवानीं विभावयामि इत्यस्य पारमार्थिको अर्थः। तो स्वयं ज्ञातुं शक्यते, यतो हि दृश्यं नास्ति तर्हि वाच्यमपि नास्ति, तद्विषये किमपि वक्तुं न शक्यते। यदानीं जानासि, यदानीं ज्ञास्यसि, यदानीं ज्ञास्यसि स्वात्मस्वरूपं तदानीं मातरं ज्ञास्यति। मम माता का चितिरूपा। ये पराचितिः या मम माता वर्तते, यत्र मम माता नाम अत्र दृष्टान्ते अस्य हेमलतायाः माता पराचितिः। दृष्टान्तः स्मर्यते पंचमे षष्ठे अध्याये। तो सा पराचितिः मम माता। तो यदानीं स्वात्मरूपं ज्ञास्यति मातरमपि ज्ञास्यति। माता चितिः तत्र किं वर्तते? श्रद्धानुरूपा धीर देवता, श्रद्धानुरूपा धीर देवता। तत्र श्रीगुरुः परमकारणभूता शक्तिः, परमकारणभूता शक्ति स्वात्मा भेदेन यदानीम् आत्मा ज्ञायते, आत्मज्ञानं भवति। और यतो हि आत्मा आत्मविमर्शात्, प्रकाशात्मा विमर्शात्, यदा प्रकाश शिवः अहं शिवः इति यया शक्त्या जानाति तस्य नाम विमर्शः भवति। तया अविनाभूतः शिवः यदानीं ज्ञायते तदानीं सा पराचितिः अपि अंजसैव ज्ञाता भवति। न हि आदेशः पठ्यताम्। तस्य निर्धर्मः किमपि अधिकं वर्तते। न ज्ञेयम् इत्यर्थः। ज्ञेयम् अन्योपदेशे। ज्ञेयत्वम् अत्र ज्ञेयत्वं भवति, ज्ञानविषयत्वं नास्ति, साक्षात् परोक्षतया तस्य किं वर्तते माण्डूक्य उपनिषदि अलक्षणमचिन्त्यम् अव्यपदेशम् एकात्मप्रत्ययसारं प्रपञ्चोपशमं शान्तं शिवम् अद्वैतम् इत्यादिभिः अव्यपदेश्यं नाम भवति केनापि वचोभिः संकेतितेन यद्वाङ्गुल्यादि निर्देशेन निरूपयितुम् अशक्यः। तो ज्ञेयं मन्योपदेशेन ज्ञातुं शक्यम् इति भावः। न ज्ञेयं तावत्तु न ज्ञेयं, ज्ञेयत्वं न भवति ज्ञप्तिमात्रत्वात्, किन्तु अन्योपदेशेन मन्ये ज्ञातुं शक्यं। तस्य निर्धर्मत्वेन वचनप्रवृत्तिनिमित्तधर्माभावात् नापि तद्वाच्यम् इति तात्पर्यम्। तत् वाच्यमपि नास्ति, दृश्यमपि नास्ति, तस्य निरूपणं कथं स्यात्? तथापि आप्तपुरुषेण ज्ञापितः आश्चर्यो वक्ता कुशलोऽनुशिष्टा इति उपनिषद्वाक्येन यः आत्मस्वात्मा भेदेन ग्राहयितुं समर्थः तेऽपि आश्चर्याः, ये च स्वात्मा भेदेन ग्रहीतुं समर्थाः तेऽपि आश्चर्या, विरला केचन भवन्ति अन्यतमाः। अतएव तद्वाच्यम्। ननु तर्हि पराचितिर्या माता तां वद इति चेदाह
ज्ञाता न हि आदेशः स्वरूपे अस्ति तत आदेष्ट्रिवर्जितम् स्वं रूपं स्वात्मना पश्य शुद्ध बुद्धि समाश्रयम्। समाश्रयम्। तो नहीं आदेशः, तत्र आदेशः तस्य उपदेशः न भवति। उपदेशादयं वादः ज्ञाते द्वैतं न विद्यते। ये वादः केवलम् उपदेशसौकर्याय भवति। उपदेशात् अयं वादः, ये गुरुशिष्यादिवादः संवादः तत्तारतम्यं केवलं ज्ञानस्य सिद्ध्यर्थं भवति, प्रसादार्थ ज्ञानस्य सिद्ध्यर्थं। वस्तुतः परमार्थतः नास्ति। तो परमार्थतः तस्य उपदेश्यत्वं नास्ति, उपदेशत्वम् अपि नास्ति। आगमिकाः यत्र सुरत्तावादः अत्र सिद्धान्तः लगति। सुरत्तावादी शक्तिपाते हेलो हेलो हेलो
ओ इदानीं ध्वनिः आयाति? आयाति स्वामी चरण आयाति ये नेट् इत्यस्मिन् कश्चित् व्यवधानं जातम्। जी। न हि आदेशस्वरूपेऽस्ति अत आदेष्ट्रिवर्जितम्। तत्र उपदेष्टृ उपदेश्यभावः तत्र नास्ति। स्वरूप तत आदेष्ट्रिवर्जितं स्वं रूपं स्वात्मना पश्य स्वबुद्धि शुद्धबुद्धि समाश्रयन्। तत्र आत्मनः कश्चित् उपदेशः इति उपदेशः अर्थात् नेति नेति इत्येव निषेधमुखेनैव आत्मनः निरूपणं भवति। आत्मव्यतिरिक्तस्य निषेधं कृत्वा यो वशिष्येत सोऽस्म्यहम् एवम् उपदेशः भवति। तो तत्र आदेश उपदेशः नास्ति और तत् आदेशवर्जितं यतो हि उपदेश्यः नास्ति। तो आत्मनः गुरोरनुग्रहेण शक्तिपातेन स्वसंविदाकारतया एव आत्मनः अभ्युपगतिः शक्यते। यतो न दृश्यं न वाच्यम् आत्मरूपं ततः तस्य न साक्षात् उपदेशः इत्याह न हि इति आदेश उपदेशः। ननु तर्हि कथं ज्ञेयम् इति चेदाह स्वात्मना शुद्ध स्वात्मरूपेण स्थितम् इत्यर्थः। तो उपदेशादयं वादः ज्ञाते द्वैतं न विद्यते। ये केवलम् उपदेशादयं वादः गुरुशिष्यादिवादः। गुरुश्च केवलं तम यदि स्वयं त्वं पदार्थं गुरोः स्वकीयं त्वं पदार्थः शोधितं शिष्यस्य त्वं पदार्थशोधने गुरुरपि समर्थः नास्ति। शिष्येन स्वयमेव तत् करणीयं भवति। अतएव स्वात्मना इति स्वात्मस्वरूपेण सिद्धः विषय विनिर्मुक्तं शुद्धचित्रूपेण स्थितम् इति भावः। यद्वा स्वात्मना स्थितं दृश्य अनात्म व्यावृत्त दृष्टमात्रात्मना स्थितम् इति भावः। स्वात्मना स्थितं आत्मन्येव आत्मानम् अनुपश्येत। आत्मनि स्थिति किं भवति? ऋग्भिरेतं यजुर्भिरन्तरिक्षं सामभिर्यत्तत् कवय वेदयन्ते त्रिस्रो मात्रा मृत्युमत्या प्रयुक्ता किम तस्माद् किम आत्मन्येव आत्मानं विद्वान् शान्तो दान्तः उपरतस्थितिक्षुः श्रद्धावित्तो भूत्वा आत्मन्येव आत्मानम् अनुपश्येत। उपनिषदि वर्तते न वा? आत्मन्येव आत्मानम् अनुपश्येत। तत् इहापि प्रोक्तं। तो कथम अनुपश्येत? स्वात्मना इति शुद्धात्मरूपेण स्थितं कथं पश्येत? विषय विनिर्मुक्तं शुद्ध चिद्रूपेण स्थितम् इति भावः। यद्वा स्वात्मना स्थितं दृश्य अनात्म व्यावृत्त यद्यदृश्यं तत्तदनात्मा जडत्वात् परप्रकाश्यत्वात् घटादिवत् इत्यत्र प्रयोगः भविष्यति। तो दृश्य अनात्म व्यावृत्त अनात्मनः व्यावर्तनं कृते सति दृष्टमात्रात्मना स्थितं स्वसंविदाकारतया स्थित्वा आत्मानं जानीहि। तत्र उपदेष्टृत्व भावः तत्र न भवति। एवं विधं को पश्यामि चेताः शुद्धायां विषयाकाररहितायां बुद्धौ। शुद्धा विषयाकाररहिताया बुद्धिर्भवति सा वस्तुतः चिति एव भवति। प्रतिविज्ञानदे प्रोक्तं चेतनपदादवरूढा चितिरेव संकोचात्मा चित्तम्। सा एव चितिः यदानीम् अशुद्धा भवति बहिर्मुखतया प्रसरति सा एव आश्यानतां प्राप्ता कठिनतां प्राप्ता चित्तम् इति नामधेयः भवति। चित्तमेव बुद्धिः चित्तमेव मनः चित्तमेव अहंकार तद्व्यापारभेदेन एका एव चितिः एक एव चित्तं मननकर्ता अहंकर्ता निश्चयकर्ता चिन्तनकर्ता इत्यादि भेदेन तस्मिन्नेव चिति रूपाणि कल्प्यन्ते। तो यदानीम् अशुद्धा तदानीं मनः बुद्धिर्वा, इदानीं शुद्धा तदानीं सा एव बुद्धिः चितिः।
चिन्मात्रतया अवतिष्ठति। बुद्धौ करणव्यापार अनपेक्षमेव स्वरूपं ज्ञेयम् इति भावः। करणव्यापार बहिर्मय इन्द्रियाणां बहिःप्रसरः भवति। देवादितिर्यगन्तानां पठ्यतां दिवाकरजी। नवमः श्लोकः। देवादितिर्यगन्तानां भान्तं भानैरभासितं भान्तं सर्वत्र सर्वस्य सर्वदा भानवर्जितं। मानवर्जितम्। मम पाठे मानवर्जितम्। तो देवादितिर्यगन्तानां भान्तं भानैरभासितं भान्तं सर्वस्य सर्वत्र सर्वस्य सर्वदा मानवर्जितम्। तो एतावता कथं पश्येत् यद् बुद्धिविषयत्वेन तु न भवति। बुद्धिः यदानीं मलीमसा, बुद्धिः यदानीम् अशुद्धा, तदानीं तु तत्र विषेन्द्रियसन्निकर्षजन्यानेव विषयान् बुद्ध्या तानेव जानाति। किन्तु सा एव शुद्धा बुद्धिः चिदिरूपा भवति। तदानीं केवलं भानमात्रं तस्य ज्ञप्तिमात्रत्वेन तस्य अवस्थितिर्भवति। देवादितिर्यगन्तानां भान्तं भानैरभासितं भान्तं सर्वत्र सर्वस्य सदा मानविवर्जितं। कथं कुत्र कदा केन निरूप्येतापि लेशतः मन्नेत्रं दर्शयेत्येव मुक्तमेतत् प्रिया अधुना। तो देवादितिर्यगन्तानां भान्तं भानैरभासितं यत् भान्तमेव भान्तम् अनुभाति सर्वं। तत् भानं यद्भवति तस्य यस्य तस्य देवस्य भानेनैव तस्य प्रकाशात्मकत्वेनैव सर्वत्र देवतिर्यगन्तादिषु यत्किमपि भानं भवति तत्सर्वं तस्य भानेनैव प्रकाशात्मकत्वेन स्वप्रकाशात्मकत्वे सति एव परप्रकाश्यानां बुद्ध्यादीनां देवादितिर्यगन्तानां बुद्ध्यादिकरणानां भानं भवति। तेषां तत्तत् विषयग्रहण योग्यता आयाति। भान्तं सर्वत्र सर्वस्य सर्वदा मानवर्जितं। तत्र मानवर्जितं भानं यस्य वेदान्तेषु सामान्य चैतन्यम् इति नाम भवति। सामान्य चैतन्येन संपूर्णं घटपटादीन् आरभ्य यद्वा मन प्रत्यक् चैतन्यं चिदाभासम् आरभ्य अन्तःकरणोभितं चैतन्यम् आरभ्य इंद्रियादिभ्यः बहिर्निर्गता वृत्तिः तया वृत्त्या व्याप्यान घटादीन् घटादिपर्यन्तं संपूर्णं व्याप्यते। सामान्य चैतन्य विशिष्ट चैतन्येन अंतःकरण संभिन्नः बोधाः प्रकाश्यते। तो एवं सर्वत्र तत् भानैरभासितम् अजस्य तात्पर्यदीपिनी पठ्यते। ननुवदृश्यं तत् कथं पश्यामि चेदाह। यदि बुद्ध्यादि अतीतं बुद्धेरपि प्रकाशकः तो तस्य ग्रहणं कथं स्यात्। देवः सदाशिवो हिरण्यगर्भः देवादितिर्यगन्तानां तिर्यगतिः अतिसूक्ष्मस्तम्भाख्यः कृमिः देवादितिर्यगन्तानाम् आत्मत्वेन भासमानः। यदि सर्वोपि सर्वेषाम् अहमस्मीति प्रत्ययः सर्वेषां भवति, अहं नास्मीति न कस्यापि प्रत्ययः अपि मन्दानां। तो अहमम् इति स्फुरणा यत् सर्वेषाम् आब्रह्मस्तम्भ पर्यन्तानां हृदये भवति स्वरसतः तद्रूपेण भासमानः। ननु तर्हि मम कुतो न भासत। यदि सर्वेषाम् अहमम् इति स्फुरणा भवति तो मम कथं न भासितम्। अहमपि मम हृदयेपि अहमर्थः यत् प्रोक्तम् अस्माभिः अधीयते तस्मिन् शिवार्गमणिदीपिकायाम् ओम नमो अहमर्थाय लोकानां सिद्धि हेतवे इत्यादि श्लोके। तो स्वात्मा भेदेन मम अस्य भानं कथं न भवति। भानैः परिचिन्नैर्दृश्याकारैर्ज्ञानैः नास्ति भासितं यस्य बुद्धेर्दृश्याकारैर् आच्छादितत्वात् नात्यन्तं भासते किन्तु घनच्छन्नार्कवद भासत एव। तो तत्र भासः किं भवति। यथा सूर्यः मेघान् प्रकाशते, सूर्यस्य प्रकाशः यत्र न भवति तत्रापि प्रकाशते। मेघाच्छन्नः
घन घन घनाच्छन्न अर्कवद् भासते। भासते। अस्य भवति सामान्य सामान्य चैतन्यम् इति नाम। दृश्याकाररहितायां बुद्धौ तु निरभ्रनभोगतार्कवत् अत्यन्त भासते। यावत् दृश्ये अभिनिविष्टः दृश्यादि संपृक्ता बुद्धिः यदानीम् अशुद्धया बुद्ध्या अपि भासं भवत्येव। यदि स्वप्रकाशात्मा न स्यात् इति शैवागमिकानां सिद्धान्तः, तो तर्हि बुद्ध्यादि बुद्ध्या ये कल्पना भवति, बुद्धि पूर्वम् अंतःकरणे कल्पना भवति स्वप्नादिषु, तो तस्यापि प्रकाशकत्वं न स्यात्। आत्मनः स्वात्मा भिन्ने परमेश्वरे स्वप्रकाशात्मनः परमेश्वरे असदि तत्र स्पष्टावभासनात् इति विकल्पादीनामपि भानं न स्यात्। यतो हि भवति तो तत्स्यापि भानं भवति सामान्य चैतन्येन, किन्तु तद्भानं कीदृशं भवति? मेघाच्छन्न अर्कवत्। दुर्दिने यदानीं सूर्यः मेघैराच्छन्नः, तदानीम् एकान्ततः अंधकारः तु न भवति, दृश्यं प्रतीयते। तो तद्वत् भानं भवति, किन्तु शुद्ध बुद्ध्या कथं भवति भानं? निरभ्रनभोगतार्कवत्। निरभ्र यद् आकाशादिरहित अभ्र मेघादिरहित आकाशे यथा सूर्यं भाति तद्वद् भवति, तद्वद् भाति। निरभ्रनभोगत अर्कवत् अत्यन्तं भासत। और बुद्धैः यदानीं मलिनया बुद्ध्या अशुद्धया बुद्ध्या घनाच्छन्न अर्कवत् भासते, अर्थात व्यवहितं भासते, बुद्धिपरिचिन्नं भासते। तो बुद्धिपरिचिन्नं यद् भासते तस्यापि भानं न स्यात्। यदि आत्मनः सुप्रकाशात्मत्वं न स्यात्, बुद्धिपरिचिन्नस्य भानस्यापि तस्यापि भानं न स्यात्, प्रकाश्यत्वं न स्यात्। किन्तु शुद्ध बुद्ध्या निरभ्रनभोगत अर्कवत् अत्यन्त भासते इति भावः। ननु बुद्धावैव भासमानत्वात् परिच्छेदः प्राप्तः इति चेदाः सर्वत्र। तत्र बुद्धावैव भासमानत्वात् बुद्धिपरिचिन्नानां प्रकाशकत्वेन भासकत्वेन एव तस्य भानं भवति इति चेत् न सर्वत्र। बुद्ध्या यत् प्रकाशते तस्यापि बुद्ध्यादि संपृक्तेन मनसा अंतःकरण उपैत तत्तत् नेत्रादि इंद्रिय परिच्छिन्नेन यद् भासते तस्यापि भासकत्वं, तत् घटपटादीनाम् अपि विषयाणामपि भासकत्वं, और आसमन्तात् स्वयं स्वप्रकाशात्मतया आत्मना अपि भासकत्वं। तत्र सर्वत्र सर्वदा घटादिकं भासमानं तद् भासा एव भासते। तत्येव अत्र शैवागमिकानां सिद्धान्तः, तान्त्रिक आगमिकानां सिद्धान्तः। भासमानं तद् भासैव भासते। सर्वत्र भासमान सूर्या लोकस्य च भित्तौ अत्यन्त अभिव्यक्तिवत् शुद्ध बुद्धौ अभिव्यक्तिरिति भावः। सूर्यस्य प्रकाशः भित्ति इत्यादिषु अत्यन्त अभिव्यञ्जते। तद्वत् शुद्ध बुद्धौ तस्य अभिव्यक्तिः विशिष्टतया भवति। ननु प्रमाण व्यापारोपरमे न तस्य भासनं स्यात्। तत् कथं सर्वदा इति चेतः सर्वत्रं तु अधिगतं, सर्वत्रे बाधा नास्ति। सर्वदा इति यद् भवता प्रोक्तं कालसापेक्षं, तत् कदाचित् भवति कदाचित् न भवति। आगमिके नित्यमलुप्त दृक्शक्तिधामः भवति सदाशिवः। सर्वत्र भासमानत्वं देश विपेक्षया काल विपेक्षया तो सुसंगतं न प्रतीयते। न प्रमाण व्यापारस्य इदानीम् उपरतिर्भवति तस्य भासनं न स्यात्। तत् कथं सर्वदा इति चेत् तदाह मानवर्जितम्। प्रमाण व्यापार विषयम् इत्यर्थः करण व्यापारस्य कर्तरि अप्रवृत्तेः अत एव अदृश्यम् अपि इति। तस्मिन् दशायामपि
भानं भवत्येव। ते स्वप्रकार यथा ये अस्मिन् दृष्टान् नाटकदीपे वर्तते, सभ्यान् नर्तकीन् एकः दीपः रङ्गशालायां प्रज्वलति, ओ नागच्छामि। तस्य प्रकाशे सभ्याः अपि अवलोक्यन्ते। नर्तक नटनाट्य यत् नाटिका चलति तस्यापि दर्शनं भवति। स तु दीपः इदानीं नटाप्यपगताः दर्शकाप्यपगताः तदानीमपि प्रज्वलति। तो तद्वत् स्वप्रकाशात्मनः येषु करणव्यापारादिषु सत्सु अपि आत्मनः प्रकाशकत्वम् असत्यपि अप्रकाशात्मकम्। नो चेत् सुगमम् अस्वाप्सं न किञ्चिदवेदिशम् इत्यादि अभावे अभावस्य प्रकाशकः कश्चित् न भवितुमर्हति। यतो हि सर्वो जनाः प्रत्येति सुगमम् अस्वाप्सं न किञ्चिदवेदिशम् इति सर्वेषां प्रत्ययः। तो तदानीं यदानीं कारणबीजावस्थायां करणेन्द्रियाणि निगृहीतानि सन्ति, तस्याः अवस्थायाः अपि प्रकाशकत्वं यदि आत्मा न स्यात्, स्वप्रकाशात्मा न स्यात्, तर्हि एवंविधः प्रत्ययः भवितुं न अर्हति। यतो हि भवति अत एव प्रमात्रप्रमाणादि व्यवहार अनपेक्षेणैव तस्य आत्मनः भासमानत्वं, भान्तं सर्वत्र व्याख्यातं सर्वस्य, सर्वस्य अत्र सर्वदा, सर्वस्य सर्वेषां सर्वदा इति काले वादिना कश्चित् शङ्का क्रियते, तस्यापि समाधानं जातं। कालस्य सर्वदा घटादिकं भासमानं तद्भासा एव भासते। सर्वत्र भासमान सूर्यालोकस्य भित्तौ अत्यन्त अभिव्यक्त शुद्ध बुद्धौ अभिव्यक्तिर्भवति। एतावता यत् प्रोक्तं तत्र शुद्ध बुद्ध्या एव अधिगम्यते। यत् अत्र निरूपितं तस्यापि अशुद्ध बुद्ध्या तस्य ग्रहणं न भवति। साक्षात् प्रत्यगात्मनः ग्रहणे तु किं वक्तव्यम्। प्रमाणव्यापार विषयम् इत्यर्थः करणव्यापारस्य कर्तरि अप्रवृत्ते अतएव अदृश्यम् अपि इति। अग्रे पठ्यतां दशमः। कथं कुत्र पठ्यतां दिवाकरमहाभागः। कदा कुत्र कदा केन। कथं कुत्र कदा केन निरुप्येतापि लेशतः अन्नेत्रं दर्शयत्येवं मुक्तमेतत्प्रियाधुना मात्राचार्यस्योपयोगो यथा नयनदर्शने निपुणोऽपि महाचार्यः कथं नेत्रं प्रदर्शयेत्। तो यस्य कथं नाम केन प्रकारेण कुत्र कस्मिन् देशे कदा कस्मिन् काले केन हेतुना अस्य निरूपणं भवति, निरूप्येतापि लेशतः। तो तत् अस्य ये वचनं कीदृशं वर्तते। प्रमाणविषयत्वाद् अत्र इदानीं ईदृशोऽयम् इति यद् निरूपणं भवति तच्च निरूपयितुम् अशक्य। तत्र दृष्टान्तं मन्नेत्रम् इति आत्मानं निरूपयेत्। यथा मन्नेत्रं दर्शयेत्येवम् उक्तमेतत् प्रियाधुना। यथा मन्नेत्रं दर्शयति इति संपूर्णं यत् रूपं दृश्यम्, अत्र ये प्रक्रिया अपि वर्तते। रूपं दृश्यं लोचनं दृक् तदृश्यं दृक्तु मानसं दृश्याधिवृत्तयः साक्षी दृगेव न तु लभ्यते। साक्षी दृष्टा न उपलभ्यते। तस्य अंतःकरणसंभिन्नत्वात् तस्य बुद्धिपरिच्छेद्यत्वेन तस्य इदङ्कारास्पदत्वेन दृश्यं न संभवति। नात्राचार्यस्य उपयोगो यथा नयन दर्शने। अत्र कश्चित् गुरुवाचार्य शिष्य गुरुवाचार्य ईश्वर प्रसादेन तस्य दर्शनं भवति इति कश्चित् यदि एवं ब्रूयात् तो न आचार्यस्य उपयोगो यथा नयन दर्शने। नेत्रस्य दर्शने आचार्यस्य तत् स्वयं मन्नेत्रम् इति स्वयमेव ज्ञातुं पार्यते। कश्चित् तव नेत्रम् अन्यस्य नेत्रम् इति नहि। मन्नेत्रम् अहं नेत्राभ्यां
अवलोकयामि तत् आचार्यस्य निपुणोऽपि आचार्य कथं नेत्रं प्रदर्शयेत्। मन्नेत्रं मम नेत्रेण शिष्यः दृश्यते। हाँ, तो आचार्य नेत्रे शिष्य दृश्येण अहं यद् दृश्यः तत् शिष्याय बोधयितुम् आचार्य अपि न शक्यते। शिष्येणैव मन्नेत्रेण आचार्यः दृश्यते इत्येव शिष्यस्य प्रत्ययः भवति। आत्मनो निरूपणीयत्वादेव आत्मदर्शने न साक्षादाचार्यस्य उपयोगः इत्याह। तो आचार्यस्य तावदेव उपयोगः भवति यावत् तत्त्वं ग्राहयेत्। तत्त्वग्रहणं यावत् भवति तावदाचार्येण शिष्यः उपदेष्टव्यः। तदनन्तरं शिष्येण स्वयमेव स्वात्माभेदेन अभ्युपगम्यते। यावत् नाभ्युपगम्यते तावत् उपदेशः नाभूत्। आचार्यस्य अत्र गुरुशिष्य ये अत्र आचार्यस्य अकिंचित् करत्वे अस्य प्रकरणस्य तात्पर्यं नास्ति। आत्मनः स्वसंवेद्यत्वे स्वप्रकाशात्मत्वे अस्य श्लोकस्य तात्पर्यम्। मर्यादया यावज्जीवं त्रयो वन्द्या आचार्यो गुरुरीश्वरः। आचार्यः गुरुः ईश्वरः यावदायुः सर्वेभ्यः तेषाम् अभिवन्दनं करणीयम् एव। गुरुज्येष्ठाभिवन्दनं केचित्सु शाखीयेषु केचित्सु अस्य नित्यकर्म इत्यस्मिन् गुरुज्येष्ठाभिवन्दनस्य नित्यकर्मसु अन्तर्भावः विद्यते। निपुणोऽपि महाचार्यः कथं नेत्रं प्रदर्शयेत्। आत्मनो निरूपणीयत्वाद् एव आत्मदर्शने न साक्षादाचार्यस्योपयोगः इत्याह। नात्रेति निपुणः कुशलः महान् तपोमाहात्म्यादियुक्तः अपि आचार्यः किं न स्यात् स स्वात्माभेदेन शिष्यं ग्राहयितुं शक्नोति। किन्तु शिष्येन स्वात्माभेदेन स्वप्रकाशात्मनः स्वसंविदाकारतया यथा अभ्युपगन्तव्यं तत् आचार्यस्य व्यापारः नास्ति। आगमिकाः यः कस्य प्रकरणम् आगतः नवविधशक्तिपातस्य प्रकरणम् आगतं मालिनीविजयवार्तिके। मालिनीविजयवार्तिके आचार्यस्य अनुग्रहेण मन्दमध्यानाम् उद्धाराय आचार्यः तान् तीव्रतम इत्यादि शक्तिपातेन तेषां तान् प्रबोधयितुं शक्नोति। किन्तु आपाततः शिष्येनैव स्वात्माभेदेन अभ्युपगन्तव्यः। यथा येन वेगचूडामण्यां वर्तते भोजनादिकं कृते सति आत्मना तृप्तिर्भवति परेषां तु न भवति। तद्वत् यद् गुरुणा ज्ञातं तद् गुरुणा एव ज्ञातं, यद् शिष्याय उपदिष्टं तद् शिष्येन यदि न ज्ञातं तर्हि नैव ज्ञातं। अतो गुरुरुपायो अत्र तदुपाय प्रदर्शनात् तत्ते वक्ष्यामि पठ्यतां दिवाकर महाभाग जी। अतो गुरुरुपायो अत्र तदुपाय प्रदर्शनात् तत्ते वक्ष्याम्युपायं तच्चिणु संयतमानसः। गुरुरुपायः इति शिवसूत्रे लिखितं वर्तते। शिवसूत्रे वसुगुप्तेन वसुगुप्तकृतिः नास्ति। वसुगुप्तः तु केवलं प्राप्तवान् एव। अतः गुरुरुपायो अत्र तदुपाय प्रदर्शनात् गुरुः उपायमात्रं। गुरुः उपाय तदुपाय प्रदर्शनात् गुरुरुपायः। गुरुरुपायः यदि शिवसूत्रे यद् लिखितम् आगमेषु तस्य अर्थः केवलम् उपायप्रदर्शनात् उपायः भवति। अस्य उपायः भवति यथा अस्य कश्चित् अलङ्कारविशेषः भवति। उपाय प्रदर्शनात् गुरुरुपायः। यथा गुरुः नौका भवति संसारसागरात् पारम् उत्तारयति, अतएव गुरुः नौका। तद्वत् उपाय प्रदर्शनात् गुरुः उपायः। उपेयस्तु गुरुणा न प्रदर्श्यते उपेय शिष्यस्य प्रत्यगात्मा खलु। ततो वक्ष्याम्युपायं तत् शृणु संयतमानसः। ननु एवं चेत् गुरुः शिष्यस्य किं कुर्यात्।
यदि गुरुणा उपदेष्टुं न शक्यते शिष्येन स्वयं अधिगन्तव्यं तर्हि किं कुर्यात् निरूपणा सामर्थ्यत्वात् उपसमीपे अयति गच्छति येन सः उपायः शिष्यस्य परागदृशो दूरा आयितम् आत्मानं प्रत्यगदृष्ट्युत्पादनेन समीपीकरोति गुरुः इति तात्पर्यम् गुरुः उपायः दर्शयति तत्र उपायः नाम पुरा आत्मा नाम कश्चित् ये आसीत् ये दशमस्त्वं न्यायेन उपायः भवति दशमस्त्वं न्यायेन दशमः मृतः और सर्वो जनः रुदति स्म तो गुरुः न ममार दशमः जीवति तो कः दशमः इति शङ्कायां त्वमेव दशमः इदानीं स्वात्मानं मिलित्वा अन्यान् गण्यतां तो दश संख्या पूर्यते तो एवं यद शिष्य भ्रमवशात् आत्मसु एकः मृतः नद्यां नौत्तीर्णः नदीं नौत्तीर्णवान् इति भ्रान्ताः शोकाकुलाश्च स्थिताः गुरुः तं भ्रमम् अवसारयेत् इत्येव गुरोः व्यापारः गुरौ उपायं योजयति उपायेन योजयति आत्मावगमे अत्र आत्मावगमे तदुपायः दशमस्त्वं न्यायेन स अहमेव दशमः इति यदानीं जानाति तदानीं तस्य दशसंख्या पूर्यते कोऽपि न मृतः सर्वे वयं जीविताः इति तेषां शोकः व्येति तस्य प्रदर्शनात् तस्मात् गुरोरुपाय प्रदर्शकत्वात् उपाय गुरुरुपाय तत्र गुरुरुपायः इति शिवसूत्रेषु भिन्ने अर्थे शाक्त उपाय प्रसंगे चित्तं मंत्रः गुरुरुपायः इत्यादिवत् तावत् त्वमात्मनि ममेत्येवं पठ्यतां जी यावत् त्वमात्मनि मम इत्येवं तु प्रतिपश्यसि ततः परं निजं रूपं यन्ममेति न भाति ते तत्त्वैकान्ते विविच्यैतद् जी अग्रे भाति गत्वैकान्ते विविच्यैतद् यद्भाति मम त्वतः तत्तज परित्यज्य परं स्वात्मानं विलक्षय अब गुरुरुपायः अत्र भार्या गुरु न भवति भवति वा न भार्या दीक्षयेत् पतिम् इति शास्त्रे आगमशास्त्रे भी वचनं वर्तते तो तद ये अतीव विदुषी ब्रह्मज्ञा वर्तते हेमलता तस्याः गुरुत्वम् अपि वर्तते सा एव भर्तारम् उपदिशति आत्मज्ञानम् उपदिशति अतएव सा गुरुः अहं हेमलता तव पत्नी तव गुरुः इति न ज्ञापयति गुरुरुपायः गुरुणा यत् उपायः दत्तं तस्य नाम गुरुर्भवति तो एवं कृत्वा सा कथयति उपायं वक्ष्यामि यन्मया उपदिश्यते यत् उपायः उच्यते स उपाय एव गुरुः तो मौंसी यदि कदाचित् राज्ञाः एवंविधा शंका स्यात् यत् अहं तव भार्या और अहं तव गुरुः वस्तुतः तो पतिरेव गुरुः भवति पतिरेव गुरुः भवति भवति न वा पतिरेव गुरुः भवति यावत् त्वम् आत्मनि मम इत्येवं प्रतिपश्यसि तत्कृते किं करणीयं गत्वैकान्ते विविच्येतत् यत्तद्भाति मम त्वतः तत्तत् परित्यज्य परं स्वात्मानम् अविलक्षय तो इदानीं रहसि गत्वा विविक्ते एकान्ते सुखमासीनः मुञ्जाद इव इशिकां धैर्येण ततः स्वात्मानं प्रावृहेत् मुञ्जादिवेशिकां धैर्येण उपनिषद् वाक्यम् एतत् गुरौ उपायपदं योजयति तदुपायः उपायः किम् आत्मविषये यावन् मम इति पश्यसि ततः परं तेभ्यो भिन्नं यद्यत् अनात्मा तत्तदृश्यम् यद्यदृश्यं तत्तद् जडं परप्रकाश्यत्वात् तत्तद् अनात्मा इति अस्य
परिसंख्यानम् इति यस्य प्रक्रियायाः परिसंख्यानम् इति नाम भवति। शरीरं प्राणम् इन्द्रियाणि देहं प्राणमपि इन्द्रियाण्यपि जनाम देहं व्यावृत्य प्राणान् व्यावृत्य इन्द्रियाणां व्यावर्तनं कृत्वा बुद्धि मनबुद्धि चित्त अहंकार अहंकार एते चतुर्णां व्यावर्तनं कृत्वा तदनन्तरं कारण शून्य स्त्रीबालान्ध जडोपमा स्त्वहमिति ये स्त्रीबालान्ध जड़ प्रकृतयः येषु एव अभिनिविष्टाः भवन्ति। शरीर प्राण और मन इत्यादिषु एतान् व्यावृत्य एभ्यः विविच्य कथं विविच्य तत् उपनिषद वाक्यम् एतत् मुञ्जात इव इशिकां धैर्येण यथा कटकारः मुञ्जात इशिकाम् इशिकां प्राकृत भाषायां सीक सीक इति पदवाच्यं सीक प्रावृहति पृथक् करोति धैर्यपूर्वकं तद्वत् अनात्मतः अत्र विभक्ति व्यत्ययः वर्तते। आत्मा आत्मना प्रावृहेत मुञ्जादिवीशिकां धैर्येण आत्मनः प्रावृहेत आत्मानम् अनात्मना प्रावृहेत पृथक् कुर्यात् तत्सर्वं व्यावर्तनपूर्वकं यः अवशिष्यते स भवति अनात्मा। तत् कोलाहले रथ्यावीथिषु यत्र क्वापि स्थितः न भवति। अतएव हेमलता कथयति एकान्ते गच्छ एकान्ते स्थित्वा एतत् विविच्य विचिर पृथक् भावः यद्वा विविच्य पृथक् कृत्वा विवेचनं कुरु ममत्वतः। तो अनात्मनि ममत्व बुद्धिं विहाय प्रत्यगात्मनि अहमीदृशः एभ्यः विलक्षण देहेन्द्रिय मनोबुद्धि प्रकृतिभ्यो विलक्षणः सच्चिदानन्दमद्वैतं परब्रह्मास्मि केवलम् इति विविच्य विचारयन् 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 स्वात्मानम् अविलक्षय। एतत् मयोक्तं यन् ममेति न भाति तत् विविच्य विवेचय। एवं विवेचन काले ममत्वेन यद् यद् भाति तत् तत् परित्यज्य अहं आत्मव्यतिरिक्तं यत् किमपि भवति तत् परित्यज्य नाहं नाहं कृत्वा तदनन्तरं योऽहं परम यन्ममत्वाक्रान्तं तत् स्वात्मा सात्मत्वेन अभिलक्षय। ममत्वाक्रान्तो अहम एतान् व्यावृत्य यो वशिष्येत सोऽस्म्यहम्। यदा ये किं वर्तते यदेतच्च यथा भावी यो वशिष्येत सोऽस्म्यहम्। तो एवं स्वात्मानं विविच्यतां यथाहं ते ममत्वेन भासनान्नात्मना नात्मता मयि संबंध मात्रादात्मीयता न स्वरूपगा अहम। तो आत्मनः दृष्टान्तं यथा भवति आत्मा पुत्र जायादिषु पुत्रेषु वर्तते आत्मा एव पुत्ररूपेण जायते इति श्रुतिः। आत्मा एव पुत्र पुत्रादिषु जायादिषु येषु सत्सु अहं भवामि येषु असत्सु अहं न भवामि इति येषु एव आत्मबुद्धिः भ्रान्तानां मोहितानां भवति। हेमलता स्वात्मानं कथयति यथाहं ते ममत्वेन भासनात् नात्मता मयि। मम भार्या इत्येव तु त्वया विचार्यते। अहं तव भार्या अहं भार्या इति न कोऽपि प्रत्येति वा? मम भार्या ममत्वं भवति भार्यायां ममत्वं भवति मम स्त्री मम पुत्रः मम गृहम् अहं गृहम् अहम भार्या अहम पुत्र इति न कोऽपि प्रतीयते। तो तत्र सम्बन्धमात्रात् आत्मीया भवति। आत्मीया नाम आत्मत्वेन अभ्युपगति यस्य आत्मत्वेन आत्माभेदेन स्वात्माभेदेन अभ्युपगतिः भवति तस्य नाम आत्मीयं न तु आत्मा। आत्मीय ये आत्मीय अस्मिन् कश्चित् प्रत्ययः वर्तते। त्वा इति कश्चित् सम्बन्धे कश्चित् प्रत्ययः वर्तते। इयसुन् वा आत्मीयते इयसुन् अपि भवितुं शक्नोति। अस्मदीया आत्मनि अस्मदीया मदीया तदीया आत्म। तो अस्मिन् आत्मबुद्धिः या भवति तत्र आत्मनः सम्बन्धे ईदृशी बुद्धिर्भवति। आत्मा एव इति कृत्वा तस्मिन् आत्मबुद्धिर्ममत्वबुद्धिर्भवति ममकारबुद्धिर्न भवति।
तो राजा भार्या उपदिशति राज्ञे अन्यथा तु यदि कश्चित् परिवारं त्यक्त्वा विजने स्थित्वा तिष्ठेत् तस्य भार्या पृष्ठतः आगमिष्यति तं ग्रहीतुम्। उत्तरकाश्याम् अभूत्। उत्तरकाश्यां कश्चित् बाबू आसीत् बङ्गदेशीयः। स उत्तरकाश्यां गृहात् पलायित्वा स तत्र कस्मिन् मठिकायां गत्वा सन्यासीदीक्षां गृहीतवान्। इदानीं सन्न्यस्ताः सर्वेभ्यः साधु सत्कृताः तिष्ठति तावत् तस्य श्वशुराः भार्या सर्वे ज्ञातिबान्धवाः तं भीषयन् तर्जयन् तत्र सम्प्राप्तः। तद्वराकः एवं श्रूयते स प्रति नीतः तैः स्वगृहं प्रति नीतः। अत्र भार्या तर्हि एव विदुषी अपि वर्तते, हेमलता ब्रह्मज्ञानिनी अपि वर्तते। सा ब्रह्मज्ञा तया स्वभरता उपदिश्यते यत् एकान्ते गच्छ, एकान्तस्थाने गत्वा तत् मया एतावता यत् शिक्षितं तन् यन् मम इति न भाति तत् विविच्यताम्। यत् अहं नास्मि, यत् अनात्मांशं पृथक्कृत्वा आत्मना स्वयं किं लिखितमासीत्, आत्मन्येव आत्मानम् अनुपश्येत। एवं विद्वान् शान्तो दान्तः उपरतस्तितिक्षुः श्रद्धावित्तो भूत्वा आत्मन्येव आत्मानम् अनुपश्येति उपनिषद वाक्यम। तो यतो हि ये हेमलेखा स्त्री वर्तते, अनया तु वेदः नाधीतम्। तो तया प्रातिभं ज्ञानम् आत्मज्ञानेन सम्पूर्णं शास्त्रे के लिखितं सर्वं स्फुरितम्। तो आत्मन्येव आत्मानम् अनुपश्य, अनात्मांशं परित्यज्य आत्मन्येव आत्मानम् अनुपश्य, स्वात्मानम् अविलक्षय। अत्र संगतः भवति एकान्ते सुखमस्यताम्। परतरे चेतः समाधीयताम्। आचार्य वाक्यार्थं च विचार्यतां भवसुखे दोषोऽनुसन्धीयताम्। उपदेश पंचके वर्तते। उपदेश पंचके वर्तते। शंकराचार्य महाभागाः एवं उक्तवन्तः, वाक्यार्थं च विचार्यतां भवसुखे। ये द्वितीयः उपदेशः वर्तते। द्वितीय उपदेशः निजगृहात् तूर्णं विनिर्गम्यताम्, एकान्ते सुखमास्यतां परतरे चेतः समाधीयताम्। केषाञ्चित् मते यदस्माभिः शिवार्गमणिदीपिका श्रीखण्डभाष्यं पठ्यते तस्मिन् शाङ्करद्वैतं नास्ति इति केषाञ्चित् प्रवादः। किन्तु उपदेशपञ्चकं येन अधिगतं तत् उपदेशपञ्चकस्य एव अस्मिन् ब्रह्मणं वर्तते। वेदो नित्यमधीयतां तदुदितं कर्मस्वनुष्ठीयतां तेन यशस्य विधीयताम् अपचितिं काम्ये मतिस्त्यज्यतां। तत्सर्वम् एनम् एव उद्दिश्य सम्पूर्णं भाष्यं उपनिबद्धं श्रीकण्ठाचार्येण। वेदो नित्यमधीयताम्। विवेचन काले किं कुर्यात्, ममत्वेन यद् यद् भाति, यद् मम नास्ति। यथा सर्वो जनाः देहं प्राणमपि इन्द्रियाण्यपि चलां देहेऽपि ममत्वं कस्यापि न भवति। मृत्योः जन्मना पूर्वं न आसीत्, मृत्योः अनन्तरं देहः न स्थास्यति। अतएव केवलं देहेऽपि कस्य ममत्वबुद्धिः, अहं देहः गौरः कृषकाणाः खरवः प्रांशुः इति बुद्धिः भ्रममात्रं भवति। देहं प्राणे अपि न भवति, इंद्रियादिषु अपि न भवति, और बुद्ध्यादौ अपि न भवति। तीक्ष्णबुद्धिवतां प्रकाशकत्वम् अपि आत्मनः एव, स्थूलबुद्धिवतां प्रकाशकत्वम् अपि आत्मनः एव भवति। बुद्धिः विदुषामपि आत्मा, अविदुषामपि आत्मा। उतैनङ्गोपादर्शनदर्शन् उदाहार्यः सदृष्टो नृयाति न। हालिका नापिता जाङ्गलिकाः उदाहार्याः सर्वेषाम् अहम् प्रत्ययारूपेण सर्वेषां हृदये स्फुरति। सदृष्टो मृळयाति नः। एवं अन्यत्रापि तत्तत् परित्यज्य परं स्वात्मानम् अभिलक्षय। अस्य परिसंख्यानविधिः इति
नाम भवति शास्त्रेषु मन्दमध्यानां ये गुरुवचोभिरेव साक्षात् सकृत्श्रवणेनैव ये पदद्वयस्य अर्थम् ऐक्यञ्च ज्ञातुं शक्नुवन्ति तेषां कृते परिसङ्ख्यानं नास्ति। यथाहं पश्यतां जी पठ्यतां दिवाकरमहाभाग यथाहं ते ममत्वेन पंचदशम अहं ते ममत्वेन सम्बन्धमात्रेयं तत्त्वरूपधर्मोऽखिलं त्यक्त्वा यत् त्यक्तुं नैव शक्यते श्रेयः समाप्नुहि। भवतां ये स्पष्टं माइक सम्यक् न चलति। यथाहं ते ममत्वेन भासनान्नात्मता मयि अहं ते ममत्वेन मम भार्या मम प्रियसी हेमलता इति त्वयि मयि आत्मता नास्ति। मयि इति सम्बन्धमात्रं मम मयि तो यद्यत् षष्ट्या सम्बन्धेन निर्दिश्यते तत्तत् अनात्मा। मम पात्रं मम चक्षुः मम चक्षुंसि मम कर्णेन्द्रियाणि इत्येव सर्वो जनाः ब्रवीति। अहं चक्षु अहं श्रोत्रिय इन्द्रिय इति कोऽपि न जानाति। पशुव्यतिरिक्तः पशवः देहाविनिविष्टाः भवन्ति। चार्वाकाः मन्दाः अहं देह एव इति ब्रुवाणा वरम् एवं ब्रूयुः। किन्तु विद्वांसः विवेकवन्तः कोऽपि यत् ममत्वेन सम्बन्धेन यत्किमपि येन सम्बद्धः तत्तत् अनात्मा भवति, आत्मा न भवति। तो यथा अहं ते ममत्वेन भासनात् अहं तव आत्मा नास्मि। हेमलेखा कथयति अहं तव ममत्वेन भानं ममत्वेन भवति, आत्मबुद्ध्या नहीं। ये अहमिदं ममेदम् इति बुद्ध्या तव अहं मम भानं भवति। अहमिदम् इति बुद्ध्या भानं न भवति। सम्बन्धमात्रता आत्मीया न स्वरूपगता हि अहम्। तो आत्मीयता यद्भवति तत् आत्मभावः न भवति। तत्तु आत्मे सद्वितीये सम्बन्धः द्वितीयेन सम्बन्धः भवति। स्वयं स्वात्मनः कश्चित् सम्बन्धः न भवितुम् अर्हति। तो सम्बन्धमात्रादात्मीय न स्वरूपगता हि अहम्। स्वरूप अहं तव आत्मा नास्मि, केवलम् आत्मीया अस्मि। तो एतदेव विचि यथा ये दृष्टान्तं दत्तं। तो सर्वो जनः सर्वाधिकं भार्यायामेव प्रसक्तः भवति, पत्न्यामेव प्रसक्तः। अतएव हेमलता आत्मनः दृष्टान्तेन ज्ञापयति अहं तव भार्या अहं तव आत्मीया किन्तु आत्मा नास्मि। ये तदेव विविच्य उपपादयति यथा न स्वरूपगता न स्वरूपान्तरभूता ममार्थम् अखिलं त्यक्त्वा यत् त्यक्तुं नैव शक्यते तमात्मानं समालक्ष्य परम श्रेयः समाप्नुहि। ममार्थम अखिलं त्यक्त्वा, ममार्थम नाम षष्ट्या संबंधेन यद् निर्दिश्यते तत्सर्वं त्यज्यताम् और यत् त्यक्तुं न शक्यते सर्वम् आत्मव्यतिरिक्तं श्रूयताम्। आत्मव्यतिरिक्तो हि अध्यस्ते आरोपिताकारे न तु तादात्म्यं भवति न तु सादृश्यं भवति। तो आत्मनि यत् किमपि समारोपितं तत्सर्वं त्यक्तुम् अतीव सुकरः। आत्मानं कोऽपि त्यक्तुं न शक्नोति। कश्चित् एवं ब्रूयात् मम मुखे जिह्वा नास्ति। तो वराका कथं कथयति? यदि मुखे जिह्वा नास्ति तर्हि मम मुखे जिह्वा नास्ति इत्यपि वक्तुं न शक्यते। तो तद्वद आत्मना आत्मानं कश्चित् अपि त्यक्तुं न शक्नोति। आत्मव्यतिरिक्तं कश्चित् ग्रहीतुमपि न शक्नोति। स्वभावतः ये अनात्मभूते आरोपिताकारे यदि ममकारः तर्हि तत्र विद्याया विलासः। यदि आरोपिताकारे वस्तुनि तत्र सम्बन्धः तत् त्यक्तुम् अतीव सुकरः। ममार्थम् अखिलं त्यक्त्वा, यत् अखिलं ममार्थं यत् मम कारेण यद् भासमानं तत् त्यज्यताम्
और यत् अहम अहंकार अहम अहम इति आत्मबुद्ध्या यत् किमपि भवति तं समालम्ब्य तं समालक्ष्य परम श्रेयः समाप्नुहि। आत्मानात्म विवेकः विवेकपूर्वकम् आत्मानं विज्ञाय समालक्ष्य आत्मव्यतिरिक्तं परित्यज्य परम श्रेयः समाप्नुहि तव परमं श्रेयं प्राप्स्यति भविष्यति। एवं ममेति भासमानम् अखिलमर्थं नाहमति निश्चयेन त्यक्त्वा त्यक्तुः स्वरूपं केवलचित् प्रकाश रूपम् अखिल त्यागावधिकम् अवधिभूतं त्यक्तुं न शक्यते। आत्मनः त्यागः कथमपि न शक्यते। कथं यदि आत्मनि सद्वितीयत्वमपि नास्ति तत्र कः कं त्यजेत। अस्य केवलं श्लोकमात्रम् इदानीं पठ्यते। इत्युक्तप्रियया हेमचूड उत्थाय वै द्रुतं ययौ अश्वं समारुह्य नगरात् बहिः तत्क्षणात् गतः। यदा तेन श्रेयपरमवाप्नुहि भार्यया सर्वो जनाः स्त्री कलत्र पुत्र मित्र और धन वित्त प्रासाद हर्म्य सैन्यम रथ वाजी कोश अमात्य दंड राज्यम इत्यादीनि एव इच्छति। तो एभ्यः विरक्तः हेमलतायाः वाक्यम् आकर्ण्य स तत्क्षणात् विरक्तः अभूत् राजा। तो द्रुतं तत्क्षणात् उत्थाय पुनः कदाचित् मायया अभिभूतः एवं न ज्ञास्यामि। ययौ अश्वं समारुह्य तत्क्षणे नगरात् बहिः तत्क्षणात् स नगरं त्यक्त्वा घोटकम् आरूढः झटिति बहिर्गतः। त्वगतः उद्यानं नन्दन समम् प्रविश्य क्षणमात्रतः वनान्तः सौधमुन्नम्रम् स्फाटिकं प्रविवेशः। वने गतः वनान्तः नन्दनसमम् आदौ प्रासादात् बहिर्निर्गत्य उद्याने गतः क्षणमात्रतः। तदनन्तरं वनस्य अन्ते अभ्यन्तरे गत्वा उन्नम्रं सौधं शिखरम् आसीत् पर्वतशिखरं तत्र प्रविवेश विसृज्यानुचरान् सर्वान् द्वारपालान् शासवत्। सर्वान् द्वारपालान् अनुचरान् विसृज्य इतः अग्रे मया साकं भवदादिभ्यः नागम्यते इति कृत्वा द्वारपालान् शासयत्। द्वारपालान् अपि उक्तवान् न कोऽप्यत्र प्रविशतु मयि एकान्ते अहं विचारं करोमि अत्र कस्यापि अन्यस्य प्रवेशः न स्यात् इति कृत्वा राजानः आमात्याः गुरवः राजा वा अप्यत्र संगतः अप्रवेश्य द्वारपालान् उक्तवान् आमात्याः गुरवः सर्वेपि अत्र कोऽपि न आगच्छति। इत्युक्तारुह्य सौधाग्र्यं स पर्वतम् आरूढः नवमीं भूमिम् आविशत्। नवमीं तत्र भूमिः भवति अस्य भूमयः सन्ति उपरि विद्यमान भूमिषु नवमीं भूमिं। तो पुरा शुभेच्छा सुविचारणा इत्यादि क्रमेण अत्र अस्मिन् नवभूमिकाः सन्ति। सर्वादौ सत्सङ्गः, तदनन्तरं सत्तर्कः सुविचारः, तदनन्तरं श्रद्धा परमेश्वरस्य शरणागतिः, तदनन्तरं एवं अस्मिन्नेव शास्त्रे भूमिकाः सन्ति। मन्ये तेषामेव अत्र पुनः उपलक्षणं भवति। ज्ञानस्य तु सप्त एव भूमिकाः सन्ति। उपरि विद्यमान भूमिषु नवमीं भूमिं सर्वलोकानाम् अवलोकनं यत्र अत्युच्च नवमीं भूमिं सर्वोपरि उपरिष्टात् यतः सर्वेपि अधस्तनीयाः दृष्टिपथम् आयान्ति सा अत्र नवमी भूमि। और तत्र गत्वा किं करोति मृदु
मृदुतूल आसने उपविष्टः अन्यवर्जितः। अन्ये पुरा एव अनेन द्वारपालाः प्रबोधिताः अत्र कस्यापि प्रवेशः मा भूत्। तत्र मनः समाधाय इदं विचारम् अकरोत्। सर्वेपि स्वात्मनो हेतो करोति विविधा क्रिया। केचित् पठन्ति शास्त्राणि तत्सर्वम् आत्मनः। आत्मलाभात् परो लाभः नास्ति इति कवयो विदुः। आत्मलाभाय एव सर्वं क्रियते। यदि आत्मलाभः एव नास्ति तद् यत्किमपि कुर्यात् तत् केन कृतं कस्य कृते कृतम् इति प्रश्ने किं वक्तुं शक्यते। स्वात्मनः सुखहेतोः आम्नायः वेदाध्ययनं शास्त्राणाम् अभ्यासः तत्सर्वम् आत्मलाभाय एव क्रियते। तो आत्मलाभाय केचन धनार्जनं वित्तोपार्जनं कुर्वन्ति, केचन पृथ्व्याः शासनं कुर्वन्ति राज्यम् अवाप्य, केचन आत्मलाभाय रिपूणां सह युद्धं कुर्वन्ति, केचन भोगैकलम्पटाः तत्सर्वम् आत्मनः कृते एव सर्वेभ्यः क्रियते। अथो यथावदात्मानम् अविदित्वा एव वै कृतं व्यर्थं स्वप्ने कृतमिव तदद्य विमृशामि तत्। तो एतावता अद्य पर्यन्तं यद् मया कृतं तत्सर्वं वृथा कृतं, यतो हि तेन आत्मलाभः नाभूत् इति रहसि विजने वनान्ते गत्वा सौधशिखरम् आरुह्य तस्मिन् मृदुल आसने तूलिकया आसनं प्रसार्य तस्योपरि उपविष्टः राजा स्वयं स्वात्मानं प्रबोधयति। तो विमर्श प्रकारं कथं विमृशति। मदर्थं भूतता हेतोर्देहोऽहं स्यां हि सर्वथा नूनं क्षत्रियदायादो घोराङ्गोऽहं न संशयः। सर्वादो कोऽहम् इति प्रश्ने सर्वेषां हृदये किम् आयाति। हम राजा हम तत्र आयाति आईडी प्रूफ आयाति। आईडी प्रूफ आयाति, फोटो अमुकः अमुकस्य सूनुः अमुक तदानीं जातः, कुत्र जातः, क्व निवसति, अमुकोऽहम् इति सर्वो जनाः जानाति। तद्वत् राजापि अहम् इति उक्ते सति मया किम् अधिगम्यते। नूनं क्षत्रियदायादो, अहं क्षत्रियपुत्रोऽस्मि, राजपुत्रः, गौरवर्णः। और इदानीम् अहन्तया समाक्रान्तस्तथैतेऽपि जना परे इति निश्चित्य दध्योतं देहं राजकुमारकः। तो अहं राजपुत्र राजकुमारः और अहन्तया इति जनानामपि आत्मा देह एव इति संभावयति। अहन्तया देहम् आत्मत्वेन दध्यौ चिन्तयामास। तो सर्वादौ उपविष्टः आत्मा देहमेव सर्वो जनाः आत्मबुद्ध्या प्रत्येति। तदेहस्य चात्मत्वं प्रतिषेद्धुं प्रत्यक्रमे अहो कथं देह एष ममतायाः समाश्रितः। तो हेमलेखया यत् प्रोक्तम् आसीत् तं तस्याः वचनं श्रुत्वा स देहः तु आत्मा भवितुं न शक्नोति। कथं नहि रुधिरास्थ्यादिसङ्घातः प्रतिक्षण विकारवान् मम रूपं भवेत् नूनं छिन्नमेतत्तु लक्ष्यते। ये छिन्नम एतत्तु छिन्नं पश्चात् जीर्णं षड्भाव विकृतया भविष्यन्ति सर्वान्ते नङ्क्ष्यति। अस्ति जायते वर्धते न जायते अस्ति वर्धते विपरिणमते अपक्षीयते विनश्यति इति षड्भाव विकाराणां यत् विकाराणां भूमिः देह मम स्वरूपं भवितुं न शक्नोति, नार्हति, प्रतिक्षणे विक्रियते और तन्मम रूपम नास्ति। काष्ठलोष समत्वेन स्वप्नादौ चान्यथा स्थितः। इदानीम् अहं स्वपिमि और स्वप्ने स्थितः, स्वप्ने क्वचित् स्वप्ने विहरामि। तो तदानीं देहः काष्ठलोष्टसमः एकस्मिन्नेव स्थाने जडवत् स्थितः और नाहं देहोऽन्य एव स्यां प्राणोऽप्येषा तथा वितौ स्वप्नादौ यत् स्वप्नशरीर स्वप्नावस्थाया अभिमानी स्वप्नावस्थायां कश्चित् शरीरम् आदाय यत् व्यवह्रियते तस्य शरीरे यत् ममत्वाभिमानी भवति तत् पृथक् भवति। तदानीं स्वप्नावस्थायां अहं क्वचित् गच्छामि, स्वप्नावस्थायाः अभिमानी स्वप्नावस्थायाः
शरीरे ममत्वम् अहमिदम् इति ममत्वं स्वप्नावस्थायाः शरीरे भवति। तो तस्मिन् तं शरीरम् उद्दिश्य तस्मिन् ममत्वपूर्वकम् एव सुखदुःखादीनां प्रसङ्गः भवति। अत एव अहं देहः नास्मि, देहात् पृथक् प्राणादिषु अहं प्राणादिकम् अस्मि इति तस्य राजा आत्मानं विचिन्तयेत्। जागृत स्वप्नयोर एकात्मत्वनिश्चयात् देहस्य पृथग्रूपत्वात् नात्मात्वम् इति भावः आदिपतेन सुषुप्ति जन्मान्तरं वा तथा विधो ममत्वाद्याश्रयः देह अहं देहः नास्मि इति प्रत्ययः यावत् तस्य दृढं जातं राज्ञः। मनोबुद्धिश्च नाहं प्राणोऽपि नास्मि, प्राणः कथं नास्मि जडत्वात्। इदानीं कश्चित् पथिकः स्वपिति चौराणां भिया पोटलिकां शिरसः स्वपार्श्वे संस्थाप्य सुखं गाढः स्वपिति, तदानीं चौरः तस्करादाय तस्य धनं मुषणन्ति, किन्तु प्राणाः चलन्त्येव। प्राणेषु यदि चैतन्यं तु प्राणाः तं चौरं कथं न गृह्णन्ति। तत्क्षणात् प्राणेन किमपि न ज्ञायते। प्राणाः जडत्वात् तेषु चलन् अपि प्राणस्य सञ्चारे सति अपि तत्र तस्करेण मम वस्तूनि अपहृतानि इति ज्ञातुं न शक्यते। अत एव जडत्वात्, परिचिन्नत्वात् और परप्रकाश्यत्वात् आत्मनः नापानेन किमासीत् तद्दिनं किमासीत्, न प्राणेन नापानेन मर्त्यो जीवति कश्चन एतैनैव हि जीवन्ति एतद्वै तत् न मध्ये वामन आसीन विश्वे देवा उपासते। तत्र स्वातन्त्र्येण प्राणापानादीनां तत्र जीवनहेतुत्वं नास्ति। तत् प्राणादीनाम् अपि प्राणादिभ्यः प्राणेषु अपि आत्माभिमानं न कुर्यात् इति। मम प्राणाः अपि नास्ति, देहस्तु नास्ति एव, प्राणम् अपि नास्ति। अहं प्राणः नास्मि, मम प्राणाः इत्येव राजा अधिगतवान्, विचारितवान्। तद्वद् मनः अपि नास्मि, बुद्धिरपि नास्मि, यत एतन्मेरितम् अतो देहादिबुद्ध्यन्ताद् अन्य एव न संशयः। तो अहं मनसः अतीतः, बुद्ध्यादि अतीतः, अन्य एव कश्चित् तेभ्यः पृथगस्मि। एवं अन्तिमः अध्यायः समाप्यते अद्य। अहं कदाचित् नास्मीति भासनाभावहेतुतः सर्वदा भासमानं स्थित एव न संशयः। तो बुद्धि अन्तात् अन्य एव एभ्यः अन्तरङ्गः, एभ्यः अपि अतीतः कश्चित् अहम् अस्मि इत्येव निश्चप्रचम्, अस्मिन् संशयः नास्ति। अहं कदाचित् नास्मीति भासनाभावहेतुतः, अहं नास्मीति भासनाया अभावः न कदानीमपि भवति। सर्वदा अहं भासमानः स्थित एव न संशयः। सर्वेषां प्रलयसुषुप्तिसाक्षित्वम् अपि मम एव। सर्वस्य भूतभौतिकस्य यदानीं प्रलयः भवति तस्य प्रलयस्य साक्षित्वम् अपि मम एव। अत एव मम सर्वदा अहं भासमान एव स्थितः। भासमानस्य तु मम केन भानम् इति स्फुटं न हि जानामि, तस्माद् एतद् न विदितं मया। तो मम आत्मनः कृते कस्य अन्यस्य कस्यचित् प्रकाशकत्वं न अपेक्षते। केन भानम्, आत्मनः केन भानम् इति न हि जानामि, तत्कस्माद् एतन्न विदितं मया। तो तत् मया आत्मनः विज्ञानं केन भवति, अन्येन केन हेतुना भवति, तन्मया कस्मात् निमित्तात् तन्न विदितम्। घनाच्छन्नार्गवत् सामान्येन भासमानस्य केन विशेषहेतुना स्फुटं भानमयम् अहमस्मि इति विज्ञानं स्यादिति न हि जानामि। तदेतत् कस्मात् निमित्तात् न विदितं, कस्मात् निमित्तां मया न विदितम्, अर्थात् अत्र ज्ञानस्य अज्ञानस्य अपि प्रकाशकत्वं ममेव। अन्यत् अविदितात् अधि, अन्यत् विदितादधि अविदितादथ केनोपनिषद वाक्यं वर्तते। ज्ञातात् अपि और अज्ञातात् अपि
अतीतः अज्ञानस्य अपि साक्षी ज्ञानस्य अपि साक्षी घटादिकं चक्षुराद्यैर्भासते भुवि नान्यतः प्राणत्वचा विभात्येष मनोज्ञानेन चूहितम् एवं बुद्धिः केन च मे भासनं नाविदं त्विदम् अधैषां भासनादेवो नात्मा भासेत मे यदि तर्हि नो विमृशाम्येतांस्ततो मे भासनं भवेत् इति निश्चित्य मनसा जहौ मानसगोचरम्। तो मनसादिकं घटादिकं यदि चक्षुरादिभिः भाष्यते तस्य भानं भवति, प्राणत्वचा स्पर्शः भवति, तत् मनसा ज्ञानेन सर्वप्रतीतिर्भवति। एवं बुद्धिः अपि एवं बुद्धिः केन च मे भासनं नाविदं त्विदं। तो बुद्धेर्मम प्रकाशकः कः अथेषां भासनादेव नात्मा भासेत मे यदि यदि एषां भासनाद आत्मनः भानं यदि न भवति तर्हि नो विमृशाम्येतांस्ततो मे भासनं भवेत्। यदि एषां भासमानेषु प्रतिबिम्ब भासनकाले शुद्धदर्पणो भासते, यथा दर्पण इदानीं प्रतिबिम्बस्य भानं भवति तदानीं दर्पणस्य न भास दर्पणः न प्रतीयते, केवलं प्रतिबिम्बमात्रं प्रतीयते। एवमेषात्मना भासनात् आत्मा न भासत इति सम्भवति। येषां तर्हि नो विमृशाम्येतांस्ततो मे भासनं भवेत् इति निश्चित्य मनसा जहौ मानसगोचरम्। तर्हि नो विमृशाम्येतान् मम भानं तर्ह्येव भविष्यति स्वात्मा भेदेन स्वप्रकाशात्मनः ज्ञानं मम तदानीमेव भविष्यति यदानीं मन बुद्धि इत्यादि प्रकाश्यानां मनबुद्ध्यादीनां सह भानं न स्यात्। जहौ मानसगोचरम् एवं दृश्यभास भासन सामान्य भावमात्मविज्ञाने ये अग्रे अस्मिन् नास्ति। तो तत् तर्हि नो विमृशाम्येतांस्ततो मे भासनं भवेत् इति निश्चित्य मनसा जहौ मानसगोचरम्। तो तत्र न तु अप्रतीतिः एषु मिथ्यात्वबुद्धिः स्यात्, येषां भानाभानेन आत्मनः भासकत्वम् और अभानम् इति न भवति इति अग्रिमे प्रसंगे भवति। धर्मं त्यज धर्मम् अधर्मं च उभे सत्यानृते त्यज उभे सत्यानृते त्यक्त्वा येन त्यजसि तत्यज। ये अस्य अग्रिमे भागे भविष्यति। तत् श्वः मीमांसया तत् श्वः विचारयिष्यामः। अति विलम्बः जातः। ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे ददतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधृतविविधभूषं दक्षिणामूर्तिमीडे। नारायण प्रणमामि सर। ओम।